अस्तौ प्रक्षालनम् गोविन्दाय नमो नमः। ॐ य पवित्रः पवित्रो वा सर्वावस्थाङ्गदोऽपि वा यः स्मरेत् पुण्डरीकाक्षम् स वा याभ्यन्तरः सुधि। ॐ पुण्डरीकाक्ष पुनादो पुण्डरीकाक्ष पुनादो पुनादु पुण्डरीकाक्षः। स्वस्ति न इन्दरो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टानेमिवदीः प्रदिशः सन्तु मह्यम् पयस्नानम् समर्पयामि मादेश्वरि गङ्गादिव्यै नमः। पयस्नानाम् ते सुद्योदकस्नानम् ॐ देवस्य त्वासविदुः प्रसवे श्रृणोत् बाहुभ्याम् पूष्णो हस्ताभ्याम् सुद्योदकस्नानीयम् जलम् समर्पयामि मादेश्वरि गङ्गादिव्यै नमः। गन्धाक्षतपुष्पाणिम नम्बयोरेतो असमासुधत्ता कर्पूरगौरम् करुणावतारम् संसारसारम् भुजगेन्द्रहारम् सदा वसन्तम् हृदयारविन्दे भवम् भवानी सहितम् नमामि। कदलीकर्वशम्भूतम् कर्पूरम् सुप्रदीपिकाम् आरारदिग्यमहम् कुरु मे वस्य मे वरदा भव। कर्पूरनिरान्दनम् समर्पयामि जलेनासीदलीकरणम् पुष्पै देवताभिवन्दनम् आरोग्यार्थे आत्माभिवन्दना दत्तम् गृहाण परमेश्वरे। मन्त्रपुष्पाञ्जलिम् समर्पयामि मातेश्वरि गङ्गादिव्यै नमः। ॐ जे तीर्थाणि प्रचरन्ति सृगास्तानि गङ्गिनः देहाग्मुसहद्रयो जणे वधन्वा नितन्मसि। नमः सर्वितार्थाय जगदाधारहितवे साष्टाङ्गोऽयम् प्रणम्यस्तु प्रयत्नेन मया कृता अन्यथा।